संस्कृत भाषा शिक्षण में आप सबों का स्वागत है। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। आगच्छन्तु संस्कृत अभ्यासं कुर्मः। मम नाम शान्तला। भवतः नाम किम्? मम नाम वेङ्कटेशः। उत्तमम्। भवतः नाम किम्? मम नाम मुकुन्दः। भवतः नाम किम्? मम नाम श्रीकृष्णः। भवतः नाम किम्? मम नाम अदितः। मम नाम अभिषेकः। उत्तमम्। मम नाम रोहितः। मम नाम अभिरामः। उत्तमम्। मम नाम अनन्तरामः। साधु। मम नाम शान्तला। भवत्याः नाम किम्? मम नाम सुनीता। उत्तमम्। मम नाम श्रुति। मम नाम अक्षता। मम नाम प्रियंका। मम नाम अश्विनी। उत्तमम्। भवत्याः नाम किम्? मम नाम प्रियंका। मम नाम सूर्य। मम नाम श्रुति। मम नाम सुषमा। मम नाम मन्त्रा। समीचीनम्। उत्तिष्ठतु, आगच्छतु, गच्छतु, आगच्छतु। रोहितः आगच्छति। रोहितः रोहितः किं करोति? रोहितः गच्छति। आगच्छतु। रोहितः किं करोति? रोहितः आगच्छति। अभिराम उत्तिष्ठतु, आगच्छतु, उपविशतु। अभिरामः उपविशति। उत्तिष्ठतु। अभिरामः उत्तिष्ठति। अभिरामः किं करोति? अभिरामः उपविशति। उपविशति। अभिरामः किं करोति? अभिरामः उत्तिष्ठति। उत्तमम्। उत्तिष्ठतु, आगच्छतु, पिबतु। सुनीता पिबति। सुनीता किं करोति? सुनीता पिबति। सुनीता पिबति। भवत्याः नाम किम्? मम नाम श्रुतिः। खादतु। सा खादति। श्रुतिः किं करोति? श्रुतिः खादति। श्रुतिः किं करोति? श्रुतिः खादति। स्नेहा आगच्छतु। पठतु। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः। स्नेहा पठति। स्नेहा किं करोति? स्नेहा पठति। स्नेहा पठति। स्नेहा पठति। अक्षता आगच्छतु। लिखतु। अक्षता लिखति। अक्षता किं करोति? अक्षता लिखति। अक्षता किं करोति? अक्षता लिखति। अक्षता लिखति। अश्विनी हसतु। उत्तिष्ठतु। हसतु। अश्विनी हसति। अश्विनी किं करोति? अश्विनी हसति। अश्विनी हसति। अभिषेकः हसतु। अभिषेकः हसति। अभिषेकः किं करोति? अभिषेकः हसति। अभिषेकः हसति। अश्विनी हसति। उपविशतु।
पश्यतु वेंकटेशः पश्यति वेंकटेशः किं करोति वेंकटेशः पश्यति वेंकटेशः किं करोति वेंकटेशः पश्यति प्रियंका वदतु कृष्णफलकं तत्र अस्ति कृष्णफलकं तत्र अस्ति प्रियंका वदति प्रियंका किं करोति प्रियंका वदति प्रियंका वदति प्रियंका किं करोति प्रियंका वदति वदति प्रियंका वदति अनन्तराम उत्तिष्ठतु आगच्छतु अनन्तरामः किं करोति अनन्तरामः आगच्छति क्रीडतु अनन्तरामः क्रीडति अनन्तरामः किं करोति अनन्तरामः क्रीडति अनन्तरामः क्रीडति अनन्तरामः किं करोति अनन्तरामः क्रीडति गच्छति पठति लिखति इत्यादि क्रियापद प्रथम पुरुष एक वचन के रूप हैं। सह एषः सा एषा भवान भवति इत्यादि पदों के साथ इनका प्रयोग होता है। जैसे सः पठति एषः खादति सा लिखति एषा वदति भवान् उत्तिष्ठति भवान् उपविशति श्रीमद्भगवद्गीता भवती पठति लिखतु भवती लिखति भवान् पिबति भवती हसति अहं गच्छामि अहम् आगच्छामि अहम् आगच्छामि अहम् उपविशामि अहम् उत्तिष्ठामि अहम् उत्तिष्ठामि अहम् पिबामि अहम् खादामि अहम् खादामि अहम् क्रीडामि अहम् क्रीडामि अहम् हसामि अहम् हसामि अहम् हसामि अहम् अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसार वर्त्मनि अहम् पठामि अहम् पठामि अहम् लिखामि अहम् लिखामि लेकिन अहम शब्द का प्रयोग करने पर गच्छामि पठामि लिखामि इन शब्दों का ही प्रयोग किया जा सकता है। जैसे अहम् गच्छामि अहम लिखामि अहम पठामि अहं वदामि भवान् किं करोति अहम पश्यामि अहम् पठामि ये सब उत्तम पुरुष एक वचन के रूप हैं। उत्तिष्ठतु भवान् उत्तिष्ठति भवान् उपविशति
पठतु श्रीमद्भगवद्गीता भवती पठति लिखतु भवती लिखति पश्यतु भवती पश्यति इदानीं भवन्तः वदन्तु अहं किं करोमि भवती गच्छति भवती आगच्छति भवती उपविशति भवती उत्तिष्ठति भवती वदति भवती लिखति भवान् किं करोति अहं लिखामि भवान् किं करोति अहं पठामि भवती किं करोति अहम् उत्तिष्ठामि भवती किं करोति अहं वदामि भवान् किं करोति अहं पश्यामि ददातु स्वीकरोतु आगच्छतु नयतु मास्तु मास्तु ददातु आप लोग गच्छति, पठति, लिखति इत्यादि शब्दों को जान ही रहे होंगे। जब हम इन शब्दों के अंत में इकार के स्थान पर उकार जोड़ देंगे तो इन शब्दों का रूप गच्छतु, पठतु, लिखतु हो जाएगा। ये सब लोट लकार के रूप हैं। किसी को कुछ निवेदन करने के अर्थ में हम इन शब्दों का प्रयोग करते हैं। जैसे अनन्तराम उत्तिष्ठतु आगच्छतु उत्तिष्ठतु हसतु कृपया उत्तिष्ठतु अत्र आगच्छतु उपविशतु संस्कृतेन कथं संख्याः वक्तव्याः इति इदानीं वयं जानीमः। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश अहम् एकं वदामि भवन्तः द्वे वदन्तु। एकं त्रीणि पञ्च सप्त नव एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश षड् सप्त द्वे द्वे पञ्च सप्त षड् दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः
नवतिः शतम् दश शतम् उत्तमम् दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः शतम् धन्यवादः संस्कृत में संख्याओं का प्रयोग हम कैसे करेंगे यह हम यहाँ सीख ही चुके हैं। संस्कृतेन कथं समयः वक्तव्यः इति इदानीं वयं जानीमः। पञ्चवादनम् कः समयः? कः समयः? षड्वादनम् षड्वादनम् कः समयः? कः समयः? कः समयः? कः समयः? एकादशवादनम् सपाद एकादशवादनम् सपाद कः समयः? कः समयः? सार्ध सप्तवादनम् कः समयः? कः समयः? सार्ध नववादनम् कः समयः? उत्तमम् पादोन एकादशवादनम् पादोन एकादशवादनम् पाद ऊन पादोन वदन्तु पादोन एकादशवादनम् कः समयः? कः समयः? उत्तमम् पादोन नववादनम् कः समयः? कः समयः? कः समयः? सपाददशवादनम् उत्तमम् महोदय कः समयः? सार्ध अष्टवादनम् सार्ध अष्टवादनं धन्यवादः वत्सा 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 उत्तिष्ठतु कः समयः? पश्यतु सार्धषड्वादनम् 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 संस्कृत में समय बताना बहुत ही सरल है। इसके लिए हमें 3-4 बातों का ध्यान रखना आवश्यक है। जैसे वादनम, किसी भी संख्या के अंत में वादनम जोड़कर हम समय बता सकते हैं। जैसे पंचवादनम षड्वादनम सप्तवादनम
सार्धनववादनम का अर्थ है 9:30। एवमेव सार्धदशवादनम, सार्ध एकादशवादनम, सार्धद्वादशवादनम। 7:45, इसे हम संस्कृत में पादोन अष्टवादनम कहेंगे। संस्कृत में पाद का अर्थ है चौथाई, उनका अर्थ है कम, इसलिए जिसमें चौथाई कम हो उसे हम पादोन कहेंगे। जैसे पादोन नववादनम, पादोन दशवादनम, पादोन एकादशवादनम। एकम, द्वे, त्रीणि, चत्वारि, इन संख्याओं के साथ जब हम वादनम शब्द को जोड़ेंगे तब इनमें थोड़ा सा परिवर्तन हो जाता है। हम इन परिवर्तनों को ध्यान पूर्वक देखेंगे। जैसे एकवादनम, द्विवादनम, त्रिवादनम, चतुर्वादनम। इदानीं वयम् एकं सुभाषितं शृणुमः। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यम्, वचने का दरिद्रता। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यम्, वचने का दरिद्रता, वचने का दरिद्रता। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। यदि वयं प्रियवाक्यं वदामः सर्वे जनाः अपि सन्तुष्टाः भवन्ति। न केवलं जनाः अपि तु सर्वे प्राणिनः अपि सन्तुष्टाः भवन्ति। अतः प्रियवाक्यमेव वदामः। प्रियवाक्यं वक्तुं धनं दातव्यं किमपि नास्ति। प्रियवाक्यकथने दारिद्र्यं कुतः? इस सुभाषित का अर्थ बहुत ही सुंदर तथा अनुकरणीय है। इस सुभाषित में कहा गया है कि हमें सबों से मधुर वचन ही बोलने चाहिए। मधुर वचन को सुनकर दुनिया के समस्त प्राणी खुश हो जाते हैं, संतुष्ट हो जाते हैं। इसीलिए हमें दूसरे लोगों से उनके अनुरूप ही बातचीत करनी चाहिए, उनसे बोलना चाहिए, मधुर वचन ही बोलने चाहिए। हमें अपने वचनों से दरिद्र कदापि नहीं होने चाहिए। अहम् इदानीम् एकां लघुकथां वदामि। काशीनगरे एकः महान् पण्डितः आसीत्। सः बहुषु शास्त्रेषु पारङ्गतः आसीत्। तस्य समीपे बहु छात्राः अध्ययनं कुर्वन्ति स्म। तस्य ख्यातिः सर्वत्र प्रसृता आसीत्। अतः दूरदूरतः छात्राः आगच्छन्ति स्म। एकदा कश्चन शिष्यः तस्य समीपम् आगतवान्। सः गुरोः नमस्कारं कृत्वा सः पृष्टवान्, भोः, अहं भवतः समीपे अध्ययनं कर्तुम् इच्छामि। अतः कृपया मां शिष्यत्वेन स्वीकरोतु इति सः उक्तवान्। किन्तु गुरुः सर्वेषां छात्राणां बुद्धिपरीक्षां कृत्वा एव तान् स्वीकरोति स्म। अतः एतस्य अपि बुद्धिपरीक्षां कर्तुं सः एकं प्रश्नं पृष्टवान्, भो वत्स, देवः कुत्र अस्ति? पृष्टवान्। तदा शिष्यः उक्तवान्, भगवन्,
देवः कुत्र नास्ति, सः सर्वव्यापी अस्ति इति प्रश्नरूपेण एव गुरुं पृष्टवान्। एतस्य उत्तरं श्रुत्वा गुरुः अत्यन्तं सन्तुष्टः जातः। सः हर्षेण तम् आलिङ्गितवान्, तम् उक्तवान् अपि, भो वत्स, भवान् बुद्धिमान् बालकः अस्ति, भवन्तम् अहं शिष्यत्वेन निश्चयेन स्वीकरोमि। सत्यं देवः सर्वव्यापी अस्ति, सर्वत्रापि अस्ति इति तम् उक्तवान्, शिष्यत्वेन अङ्गीकृतवान्। एवं सः शिष्यः तत्रैव उषित्वा विद्याभ्यासं कृतवान्, गुरोः आशीर्वादं प्राप्तवान्। भवन्तः कथां ज्ञातवन्तः किल?